आयुष्मान भव वत्स अधीतेषु उत्तमं किम् श्रवणं कीर्तनं पादसेवनम् इन्दनं दास्यं सख्यम् आत्मनिवेदनम् एषा नवविधा भक्तिः अधीतेषु उत्तमम्। कः सः विष्णुः? सः मम देवः। कुत्र अस्ति तव देवः? सर्वत्र अस्ति। अस्मिन् स्तम्भे अस्ति किम्? अस्त्येव। केशवारत नरहरि रूपा केशवारत नरहरि रूपा केशवारत नरहरि रूपा केशवारत नरहरि रूपा जय जगदीश हरे हरे चलय विक्रमणे हरे मुकुट बलिमधुर वामना
किम् अपेक्षितम् त्रिपादपरिमित भूमिं याचे प्रथमम् त्रिपादपरिमित भूमिं याचे प्रथमम् द्वितीयं तृतीयं कुत्र मच्छिरसि मच्छिरसि हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचा रामो भजे श्यामलो मध्ये रामो भजे
श्रुति जातम् श्रुति सदय हृदय दर्शित पशु सदय हृदय दर्शित पशु बुद्धं शरणं गच्छामि धम्मं शरणं गच्छामि संघं शरणं गच्छामि बुद्धं शरणं गच्छामि